इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। G20 शिखरसम्मेलनम् अद्य सायं ब्राजीलस्य रियो डी जेनेरियो इत्यत्र समारभत। शिखरसम्मेलनेऽस्मिन् प्रधानमन्त्री मोदी विभिन्नैः वैश्विकविषयैः सह भारतस्य दृष्टिकोणं, गतवर्षस्य घोषणापत्रस्य परिणामान् अपि उपस्थास्यति। सर्वोच्चन्यायालयेन अद्य ग्रेप इत्यस्य चतुर्थचरणान्तर्गतं कठोरतम प्रदूषणनिवारक उपायानां कार्यान्वयनेन सह विलम्बस्य च विषये दिल्लीसर्वकारम् उद्दिश्य प्रश्नः कृतः। अपि च दिल्लीप्रदेशस्य प्राक्तनः मन्त्री आम आदमी पार्टीति दलस्य नेता च कैलास गहलोतः अद्य भारतीय जनता पार्टीति दलेन सह संयुक्तः। अथ वार्ताः विस्तरेण। 19तमं G20 शिखरसम्मेलनम् अद्य सायं ब्राजीलस्य रियो डी जेनेरियो इत्यत्र आधुनिककलासंग्रहालये समारभत। सदस्यदेशानां प्रमुखाः अन्ताराष्ट्रिय संघटनानां प्रतिनिधयश्च विभिन्नसत्रेषु भागं भजिष्यन्ति। अस्य वर्षस्य प्राथमिकतायाः क्षेत्रेषु चर्चां च चर्चिष्यन्ति। विश्वस्य अनेके नेतारः सम्मेलनेऽस्मिन् भागं ग्रहीतुं सम्मेलनस्थलं प्राप्नुवन्तः सन्ति। अस्मात् सम्मेलनादतिरिच्य श्रीमोदी विश्वस्य प्रमुखैः नेतृभिः सहापि उपवेशनानि कर्तुं प्रभवति। श्रीमोदिना सह अमेरिकादेशस्य राष्ट्रपतिः जो बाइडेनः, चीनदेशस्य राष्ट्रपतिः शी जिनपिंगः च तेषु नेतृषु समाविष्टौ स्तः यौ द्विदिवसीयेऽस्मिन् शिखरसम्मेलने प्रातिभागितां करिष्यतः। प्रधानमन्त्री नरेन्द्र मोदी स्वकीयायाः त्रिदेशानां यात्रायाः द्वितीये चरणे अद्य प्रातः ब्राजीलदेशं सम्प्राप्तः। भारत ब्राजील दक्षिणाफ्रिकायाश्च त्रिकुटिः G20 चर्चासु सक्रियतमास्ति। कार्यक्रमावधौ प्रधानमन्त्री मोदी विभिन्नेषु वैश्विकविषयेषु भारतस्य दृष्टिकोणं प्रस्तोष्यति। अनेन सह श्रीमोदी G20 गतवर्षस्य नवदिल्ल्यां समायोजितस्य शिखरसम्मेलनस्य घोषणापत्रस्य परिणामैः सह भारतद्वारा समायोजितस्य वॉइस ऑफ द ग्लोबल साउथ इत्यस्य अपि परिणामानां चर्चां विधास्यति। अस्य वर्षस्य शिखरसम्मेलनस्य ध्येयबिन्दुरस्ति एकस्य न्याययुक्तस्य सातत्ययुतस्य च विश्वस्य निर्माणमिति। ब्राजीले भारतीय राजदूतः सुरेश के रेड्डी इत्येषः सबलं प्रोक्तवान् यत् भारतं क्षेत्रस्य नेतृत्वरूपेण वैश्विक दक्षिणदेशानां हितरक्षणार्थम् अन्यदेशैः सह संवादं कुर्वदस्ति। G20 इत्यस्य शिखरसम्मेलने भागं ग्रहीतुं प्रधानमन्त्रिणः मोदिनः ब्राजीलयात्रायाः विषये आकाशवाण्या सह जाते विशेषसाक्षात्कारसंवादे श्रीरेड्डीवर्यः अवदत् यत् ब्राजीलेन दक्षिण अफ्रीकादेशैश्च सह G20 ट्रोयका इत्यस्य सदस्यत्वेन भारतं संयुक्तरूपेण समूहस्य कार्याचरणम् आकारं प्रति नयति। झारखण्ड महाराष्ट्रयोः विधानसभा निर्वाचनाय प्रचाराभियानम् अद्य सायं समाप्तम्। झारखण्डे विधानसभा निर्वाचनस्य द्वितीये चरणे 38 निर्वाचनासनेषु मतदानं भविष्यति। महाराष्ट्रस्य च सर्वेषु 88,200 निर्वाचनासनेषु एकस्मिन् चरणे मतदानं भविष्यति। 4 राज्येषु 15 विधानसभा क्षेत्राणाम् उपनिर्वाचनाय अपि प्रचाराभियानं समाप्तम् अभवत्। उपनिर्वाचनेन सह झारखण्ड महाराष्ट्रयोः विधानसभा निर्वाचनम् आलक्ष्य मतानां गणना शनिवासरे भविष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सौम्येव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च वायोर्गुणवत्ता इतोपि अधोगता। अद्य अपराह्णे 1 यावत् AQI इति वायुगुणसूचकाङ्कः 90-400 स्तरम्
अत्यक्रामयत्। केन्द्रीय प्रदूषण नियंत्रण संस्थानम् इत्यस्य अनुसारं दिल्ल्याः केषुचित् भागेषु वायुगुणसूचकाङ्कः 500तममितः संसूचितः। दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च वायोर्गुणवत्तायाः गभीरस्थित्या प्रदेशे दृश्यता न्यूना सञ्जातास्ति। अनेकाः रेलसेवाः विमानसेवाश्च बाधिताः सञ्जाताः। प्रायः 11 विमानयानानि विलम्बितानि, 7 विमानानां च यात्रामार्गाणि परिवर्तितानि सन्ति। उत्तर रेल विभागेन संसूचितं यत् 13 रेलयानानि सविलम्बं प्रचलन्तीति। दिल्ली विमानस्थानक प्राधिकरणेन यात्रिणः परामृष्टाः सन्ति यत् ते स्वविमानसेवा प्रदातृभिः सह सम्पर्कं कुर्युरिति, यतः निम्नदृश्यता अद्यापि वर्तते येन विमानपरिचालनं प्रभावितुम् अर्हति। दिल्लीप्रदेशस्य प्राक्तनः मन्त्री आम आदमी पार्टीति दलस्य नेता च कैलास गहलोतः अद्य भारतीय जनता पार्टीति दलेन सह संयुक्तः। अवसरेऽस्मिन् भारतीय जनता पार्टीति दलस्य वरिष्ठः नेता मनोहरलाल खट्टरः, राष्ट्रीय उपाध्यक्षः वैजयन्त पाण्डाश्च दिल्लीप्रदेश कार्यालये दिल्लीप्रदेशाध्यक्षेण वीरेन्द्र सचदेवा इत्यनेन सह उपस्थितौ आस्ताम्। ह्यः एव श्री गहलोतेन आपेति दलात् त्यागपत्रं दत्तमासीत्। तेन आपेति दलसंयोजकाय श्री अरविन्द केजरीवालाय त्यागपत्रदानानन्तरम् उक्तं यत् दलमिदं सम्प्रति गभीरसङ्कटानां साम्मुख्यं करोतीति। तेन एतदपि उक्तं यत् राजनैतिकमहत्वाकाङ्क्षाः दलस्य सङ्कल्पान् समुल्लङ्घयन्त्यः सन्ति। जनानां बहुविध अपेक्षाश्च अपूर्णाः एव सन्तीत्यपि। केन्द्रीय वित्तोद्योगमन्त्रिणा निर्मला सीतारामन् इत्यनया अद्य भारतीय स्टेट बैंक इत्याख्यस्य वित्तागारस्य अतुलनीयायाः विकासगाथायाः प्रशंसा कृता। मुम्बईनगरे अस्य कोषागारस्य मुख्यशाखाभवने शताब्दसमारोहे वित्तमन्त्रिणा प्रोक्तं यत् इम्पीरियल बैंक ऑफ इंडिया इत्यस्य निर्माणाय त्रयाणां प्रमुखकोषागाराणां विलयः विहितः आसीत्, यो हि सम्प्रति स्टेट बैंक ऑफ इंडिया इत्यभिधेयेन विहितोऽस्ति। अस्य कोषागारस्य 20-तमे वर्षे अस्य कोषागारस्य आराष्ट्रं 250 संख्याकाः शाखाः आसन्। सम्प्रति एताः शाखाः 22,000 सञ्जाताः सन्ति। 65,000 ATM इति केन्द्राणि सन्ति, यत्र 50 कोटिजनाश्च अस्य कोषस्य ग्राहकाः सन्ति। सम्प्रति अवसरेऽस्मिन् एतदपि समुल्लिखितं तया यत् SBI इति कोषः फॉर्च्यून 50 इति सुविदितसूच्याम् अनुस्यूतः एकमात्रं भारतीय वित्तकोषः अस्तीति। भारतेन अस्मै वर्षाय 7% GDP इति सकलगृहोत्पादस्य 7% वृद्धिप्रतिशततया सह G20 इत्यस्मिन् नवोन्नतिं सम्प्राप्तम्। माई गॉव इत्यनेन एकस्मिन् सामाजिक सन्देशपटले एकस्मिन् सन्देशे प्रोक्तं यत् एषा उपलब्धिः भारतस्य सुदृढ अर्थव्यवस्थां संसूचयतीति। इंडोनेशिया 5% वृद्धिमितेन सह द्वितीये, चीनश्च 14.8% वृद्धिमितेन सह तृतीये स्थाने वर्तेते। राष्ट्रीय युव महोत्सवः अग्रिमवर्षे जनवरी मासस्य 11-12 दिनाङ्कयोः विकसित भारत युव नेत्री संवादः इत्यस्य रूपेण आचरिष्यते। केन्द्रीय युवा कार्य क्रीडा मन्त्री डॉक्टर मनसुख मांडविया अद्य नवदिल्ल्यां वार्ताहर सम्मेलनं सम्बोधयन् एतत् उद्घोषितवान्। स्वस्य अभिभाषणस्य समये श्री मांडवीयः अवदत् यत् एषः मञ्चः राष्ट्रस्य युवशक्तिं प्रधानमन्त्रिणः नरेन्द्रमोदिनः समक्षं संवादं कर्तुं स्वकीयं दृष्टिकोणम् उपस्थापयितुं च अवसरं प्रदास्यतीति। इति वार्ताः।